गोविन्दाग्नेयगरुणोऽध्वजवराह नरसिंहस्तु नैऋति वारुण्यकेशवरक्षतवायभ्यामधुसूदनो उदरे शिखरपातु अश्वानकपातु वामनः वासुदेव सुरशिरोमावपर्शे दक्षिणस्य सुदर्शनः सामकृष्ण सदा रक्षित परमानन्दमाधव उपविष्टातु विप्रक्षन्तु संकर्षताः पुष्पांजलि समर्पयामि। हरि ओम सुतरी।